देवं जगत्कारणमीश्वरं प्रपद्ये सत्यसङ्कल्पं नित्यविज्ञानविग्रहं यतीयस्तर्ककिरणैरान्तरद्वान्तसन्ततिं सन्तस्तरन्ति भास्वन्तम् अक्षपादं नमामि तम्। प्रत्यक्षादि प्रमाणानां परीक्षायां लक्षणपरीक्षा इत्यस्ति। लक्षणसिद्धिर्भवति वा न वा इति परीक्षा। तत्र इन्द्रियार्थसन्निकर्ष उत्पन्नं ज्ञानं प्रत्यक्षमिति प्रत्यक्ष सामान्य लक्षणे इंद्रियस्य अर्थस्य संबंधः इंद्रियं तत्र प्रमाणं भवति। अर्थः गन्धादि विषयाः प्रमेयाः। यदि अर्थस्य सिद्धिर्प्रथमं भवति तदैव लक्षणसिद्धिः। अर्थेन प्रमाणस्य संबंधे जाते इंद्रियार्थसन्निकर्षः उत्पन्नः भवति। तदेव इंद्रियार्थसन्निकर्ष उत्पन्नं ज्ञानं प्रत्यक्षं जायते। अतः तद् ज्ञानस्य हेतुः इंद्रियार्थसन्निकर्षः पूर्वं जायते वा पश्चात् जायते वा युगपत् जायते वा इति विकल्प्य त्रैकाल्य असिद्धेः इत्युक्तं पूर्वपक्षिणा। तत्र युक्तः यः प्रदर्शिताः तस्य समाधानत्वेन 12 सूत्रे त्रैकाल्य असिद्धेः प्रतिषेध अनुपपत्तिः इति एकं सूत्रमस्ति। अत्र पूर्वपक्षसूत्रमिति लिखितं, वस्तुतः सिद्धान्तसूत्रमेव यत्। पूर्वपक्षसूत्रं न, सिद्धान्तसूत्रम् एतत्। 12 13 सूत्रे अपि सिद्धान्तसूत्रे एव। अनन्तरमपि अत्र पूर्वपक्ष सिद्धान्तसूत्रे एव भवति। न त्रैकाल्य असिद्धेः प्रतिषेध अनुपपत्तिः। प्रतिषेधस्यापि सा एव स्थितिः इति उत्तरम्। किमिति इत्युक्ते प्रतिषेधः सिद्धः भवति चेत्, प्रामाण्येन सिद्धः भवति चेत् प्रतिषेधस्य प्रामाण्य अपेक्षा इति अस्ति। यतः प्रमाणं विना प्रतिषेधोऽपि न सिद्धेत्। अतः तथा वक्तव्यं भवति। एवं 13 सूत्रोक्तं सर्वप्रमाणप्रतिषेधाच्च प्रतिषेध अनुपपत्तिः। यदि प्रतिषेधस्य प्रामाण्यं न इष्यते चेत् अथवा प्रतिषेध सर्वस्यापि प्रमाणस्य प्रतिषेधः क्रियते चेत् प्रतिषेधः सिद्धः इति अनेनैव सर्वप्रमाणप्रतिषेधः जायेत। कुतः? प्रत्यक्षं प्रमाणं हि सर्वप्रमाणानाम् आश्रयत्वेन दृश्यते। प्रत्यक्षप्रमाणं विना कस्यापि प्रमाणस्य प्रवृत्तिर्नास्ति।
अतः प्रतिषेधोऽपि यदि प्रमाणं प्रतिषेधस्य प्रामाण्यमिष्यते चेत् तद् प्रामाण्यसिद्ध्यर्थं प्रत्यक्षप्रमाणम् अङ्गीकार्यम् इत्यर्थः। तद्विना प्रतिषेधोऽपि न सिद्ध्यति। अतः प्रतिषेधस्य प्रामाण्येव न सर्वप्रमाणविप्रतिषेधः। विप्रतिषेधः इत्युक्ते सम्प्रतिषेधः इत्यर्थः। सर्वेषां प्रमाणानां विरोधापत्तिः, सर्वेषां प्रमाणानाम् अभावः एव तथा सिद्ध्यति इत्यर्थः। यदि प्रामाण्य प्रतिषेधाय तत्प्रामाण्ये इदं सूत्रं पठितं वा न पठितं? 14 सूत्रं तत्प्रामाण्येव न सर्वप्रमाणविप्रतिषेधः। तद् प्रामाण्येव न सर्वप्रमाण विप्रतिषेधः। यदि प्रतिषेध लक्षणे स्ववाक्ये पूर्वपक्षवाक्ये तेषाम् अवयवानाम् अवयव आश्रितानां प्रत्यक्षादीनां प्रामाण्यम् अनुज्ञायते चेत् पूर्वपक्षिणा तत्र प्रामाण्यमस्ति इति, प्रतिषेधस्य प्रामाण्यमस्ति इति अनुज्ञायते चेत्, स्वीकरोति चेत्, तथैव सिद्धान्तिवाक्येऽपि इत्युक्ते प्रमाणलक्षणेऽपि परवाक्येऽपि अवयव आश्रितानां प्रामाण्यं प्रसज्यते एव। अत्र येनैव हेतुना पूर्वपक्षे स्वपक्षं स्थापयति तेनैव हेतुना परपक्षोऽपि सिद्धान्तिपक्षोऽपि स्थापितः स्यादित्यर्थः। अतः प्रामाण्य अंशे अविशेषात् यदि प्रतिषेधस्य प्रामाण्यम् अस्ति ततः प्रत्यक्षस्यापि लक्षणस्य प्रामाण्यम् अस्त्येव इति। तत्र अविशेषात् एवं भवति। यदि एवं च न सर्वाणि प्रमाणानि प्रतिषिध्यन्ते इति, ततः एकांशेनापि पूर्वपक्षिणा प्रतिषेधम् अङ्गीकरोति, प्रतिषेधस्य प्रामाण्यम् अङ्गीकरोति। मया उच्यमानः प्रतिषेधः प्रमाणसिद्धः इति येन केनापि अंशेन अङ्गीकरोति तेनैव एतद् ज्ञातुं शक्यते सर्वाणि प्रमाणानि न प्रतिषिद्धानि इति। यदि सर्वाणि प्रमाणानि न प्रतिषिद्धानि किं प्रमाणम् अवशिष्टम्? येन अप्रतिषिध्यमान प्रमाणेन पूर्वपक्षी स्वपक्षं स्थापयति। निषेधकः स्वपक्षं येन प्रमाणेन साधयति तदेव प्रमाणं प्रत्यक्षादीनामपि साधकं भवति इति आशयः। अतः एव उक्तं तत्र यदि स्वयमेव ब्रवीति सः न मम वाक्यम् अप्रमाणम्, अहं प्रतिषेधं करोमि किन्तु मम वाक्यम् अप्रमाणम् इति स्वयमेव वदति, तदा किं भवेत्? वदतो व्याघातः इति भवेत्। वदतो व्याघातः इत्युक्ते स्वमेव वाक्यं स्वेनैव वाक्येन हन्यते इत्यर्थः। कश्चन वदति अहं मौनी अस्मि, मौनम् आचरन् अस्मि इति स्वयमेव वदति चेत् तत्र किं प्रमाणं? मौनी इत्युक्ते मौनमाचरति, सैलेन्स्। स्वयमेव वदति चेत् वदतो व्याघात इत्युक्ते। यदि मौनी अस्ति वदितुं न भाषणं न युक्तं किन्तु भाषते चेत् कथं मौनी? अतः मौनी सन् भाषितुं नार्हति। यदि भाषते सः मौनी नास्ति इति। अतः अहं मौनी इति कथनमेव वदतो व्याघातः इत्युच्यते। एवमेव मम वाक्यं प्रमाणम् इति मत्वा एव अहं वाक्यं वदामि।
यदि मम आशयः प्रमाणमेव नास्ति मम वाक्यं किमर्थं वचनं भवति तदा वचनमेव न भवति। अतः येन केनचित् अंशेन प्रतिषेधवाक्यस्य प्रामाण्यम् अङ्गीकार्यं तेनैव अंशेन प्रत्यक्षादीनामपि प्रामाण्यं सिद्ध्येत्। ततः परम् अग्रे यद् कर्तव्यं तद् अनन्तरं कुर्मः, किन्तु एतावत्पर्यन्तं सिद्ध्यति एव। अतः त्रैकाल्य असिद्धेः इति पूर्वपक्षिणा यदुक्तं प्रमाणपरीक्षायाम् अष्टमसूत्रे पूर्वपक्षसूत्रं मुख्यं सूत्रमस्ति, अनन्तरं तस्य व्याख्या, तद् न सिद्ध्यति इत्यर्थः। तद् एतावत्पर्यन्तं न सिद्ध तद् न सिद्धं भवति। अनन्तरम् अत्रापि सिद्धान्तसूत्रमेव, पूर्वपक्षसूत्रं न, पञ्चदशसूत्रमपि। त्रैकाल्यप्रतिषेधश्च शब्दा आदोद्य सिद्धिवत् तत्सिद्धेः शब्दाद आदोद्य सिद्धिवत् तत्सिद्धेः। अत्र तकारस्य दकारार्थः त्रैकाल्य अप्रतिषेधश्च शब्दाद् आदौद्य सिद्धिवत् तत्सिद्धेः इति। अत्र किमर्थम् इदमुच्यते इत्युक्ते कालत्रये यत्रापि कालत्रये प्रतिषेधः इति कालत्रये प्रमाणानां प्रमेय ग्राह्यत्वस्य प्रतिषेधे उत्पन्ने यस्य प्रतिषेधः जातः सोऽपि शब्दादेव भवति इति। यतः आदोद्यम् इत्युक्ते वाद्ययन्त्रम् इत्यर्थः। आदोद्यं वाद्ययन्त्रम्, आदोद्य सिद्धिः। त्रैकाल्य अप्रतिषेधः च शब्दाद्, शब्देनैव त्रैकालिक प्रतिषेधः उच्यते चेत् कथं वक्तुं शक्यते शब्दः एव प्रमाणम् इति। शब्दप्रमाणात् त्रैकाल्य निषेधः कथं वक्तुं शक्यते? न वक्तुं शक्यते। यथा वाद्ययन्त्रे आदोद्य सिद्धिवत् तत्सिद्धेः। कश्चन वाद्ययन्त्रं वीणादिकं वादयति, तत्र वीणावादने यः शब्दः सिद्धः, वाद्ये उत्पन्नः शब्दः, तेन शब्दद्वारा शब्दो उत्पादकः शब्दो उत्पादकं वाद्ययन्त्रमस्ति इत्येव ज्ञातुं शक्यते। कुत्रापि शब्दः श्रूयते चेत् वाद्ययन्त्रः शब्दः श्रूयते, शब्दं श्रुत्वा स शब्दः नास्ति इति वक्तुं न शक्यते। शब्दं श्रुत्वा कस्मादपि वाद्ययन्त्रात् स शब्दः जातः एव भवति इति निश्चेतव्यं भवति, तत्र सिद्धिरस्ति। अतः वाद्य आदौद्यवत् वाद्ययन्त्रशब्दवत् शब्दश्रवणे एव वाद्ययन्त्रस्य सिद्धिर्भवति इत्यर्थः। एवमेव प्रतिषेधकथने एव स शब्दप्रमाणत्वेन सिद्धः भवति, तद् वाक्यं सिद्धं भवति। अन्यथा वाक्य उच्चारणमेव न भवेत्। अहं नास्मि इति प्रतिषेधः नैष्यते केनापि, अहं नास्मि इति वक्तुं न शक्यते। अतः कथनकाले कथनशब्दश्रवणेनैव तत्र प्रामाण्यम् अङ्गीकुर्मः इत्यर्थः। अन्यथा वचनं व्यर्थं भवति। यदा शब्दं श्रुत्वा वाद्ययन्त्रस्य सिद्धिर्भवति, एवमेव तत्सिद्धेः इत्यर्थः। अत्र सामान्यनियमः उपलब्धिः ज्ञानमिति पूर्वोक्तम्। यत्र उपलब्धिः ज्ञानमस्ति
तत्र किमपि प्रमाणं प्रवर्तयेदेव। विना प्रमाणं ज्ञानसिद्धिर्नास्ति। एतत्तु भ्रमस्थलेपि एवमेव। भ्रमस्थले सर्पादीनां ज्ञानं भवति, तत्तु ज्ञानत्वेन सिद्धमेव भवति। सर्पज्ञानमिति ज्ञानं सिद्धमेव, किन्तु यस्मिन् अधिकरणे तद् ज्ञानं सिद्धं तद् मिथ्या, तद् सम्यक् नास्ति। किन्तु ज्ञानं तु पुनः अपि स्मरामः। रात्रौ मया सर्पः दृष्टः, रज्ज्वां सर्पः दृष्टः इति प्रातःकाले अपि स्मरति एव। अतः ज्ञानत्वेन तद् ज्ञानं, किन्तु यथार्थज्ञानं नास्ति। कुतः? यथार्थज्ञानस्य लक्षणं भवति यस्मिन् अधिकरणे यद् ज्ञानं भवति तेनैव रूपेण तद्भवेत्। अतस्मिन् तद्बुद्धि मास्तु, तस्मिन्नेव तद्बुद्धिरस्तु, तत्प्रकारकज्ञानं भवेत्। अत्र तु रज्जुप्रकारक वस्तुनि सर्पप्रकारकज्ञानम्, अथवा रज्जो अधिष्ठाने सर्पप्रकारकज्ञानम् इत्यस्ति। अतः सर्पज्ञानं वस्तुतः नास्ति, तथापि ज्ञानत्वेन अस्ति। सर्प इति विशेषणं नास्ति, ज्ञानत्वेन तु अस्ति एव। विशेषणस्य प्रकारता इष्यते, स प्रकारः भिन्नः। तस्मिन् तद्बुद्धिरिति न, अतस्मिन् तद्बुद्धि। बुद्धिस्तु अस्ति एव, उपलब्धिस्तु अस्ति एव। एवमेव अत्र निषेधवाक्यं वा अस्तु, अंगीकारवाक्यं वा अस्तु, वाक्यत्वेन शब्दप्रमाणं तद्भवति। निषेधवाक्यं सत्यं वा असत्यं वा इति परीक्ष्य अनन्तरं निश्चिनुमः। इदानीं वाक्यप्रमाणं तु अस्ति एव। एवमेव अत्र वाद्ययन्त्रस्य उदाहरणमपि दत्तमस्ति। अनन्तरं अनन्तरसूत्रे प्रमेयताच्च तुला प्रामाण्यवत्। अत्र प्रमेयता इति अस्ति, प्रमेयताच्च तुला प्रामाण्यवत्। इदानीं प्रमाणप्रमेयोः प्रमेयस्य पूर्वसिद्धिर्वा प्रमाणस्य पूर्वसिद्धिर्वा इति प्रश्नः उत्थापितः पूर्वपक्षिणा पूर्वं। तद् अनुसृत्येव एतावत् पर्यन्तं चर्चा सञ्जातापि। इदानीं सिद्धान्तिना उच्यते, एतदपि सिद्धान्तसूत्रमेव, प्रमेयता च तुला प्रामाण्यवत्। यथा तोलने किं भवति? तुलायां तोलनसमये किं भवति? एकत्र तुलायाः एकस्मिन् पार्श्वे प्रमाणं स्थापयति। एक किलो पर्यन्तं वा 10 किलो पर्यन्तं वा इत्यादिकं प्रमाणं स्थापयति। तत् प्रमाणमित्युच्यते। मानं स्थापयति। अपरस्मिन् पार्श्वे वस्तु यत् किञ्चित् आवश्यकं तद् स्थापयति। द्वयमपि एककाले भवति। एककाले एव द्वयोः सम्बन्धः भवति। तदैव तोलनं नाम क्रिया भवति। 1 किलो इति शाली वा किमपि अस्तु, 1 किलो इति भवति। मानम् एकत्र, यस्य मानं भवति तद् अन्यत्र, द्वयोः समताभावेन भवति इति। एवमेव अत्रापि अंगीकार्यम्। इत्युक्ते प्रमेयता कदा सिद्ध्यति? प्रमाणकाले सिद्ध्यति। प्रमाणप्रवृत्तिकाले प्रमेयता एकस्मिन् पार्श्वे। अपरस्मिन् पार्श्वे प्रमाणं स्थापयति इत्युक्ते प्रमाणस्य प्रमाणत्वमपि
प्रमेयम् अधिकृत्य भवति। प्रमेयम् अङ्गीकृत्य एव प्रमाणता। प्रमेयं विना प्रमाणता नास्ति। स्वतःप्रमाणत्व इत्युक्ते चक्षुषः प्रमाणत्वं कदा आयाति? यदा चक्षुषा रूपं पश्यामः। रूपदर्शनसमर्थं चक्षु भवति चेत् तदा चक्षुषः प्रामाण्यम्। अन्यथा प्रमाणकथनेन किं प्रयोजनं? प्रयोजनं किमपि नास्ति। अत एव द्वयोः तुलनात्मकदृष्ट्या प्रमेयता तु तुला प्रामाण्यवत् समकाले भवति इति सूत्रकारस्य अभिप्रायः। समकाले एव भवति। यदा पिता पुत्रयोः यस्मिन् क्षणे पुत्रः जातः स पुत्रः भवति, तस्मिन् क्षणे एव पितृत्वमपि तस्य पुरुषस्य लभते। द्वयोः समकाले भवति। पुत्रता पितृता इति द्वयोः समकालत्वमस्ति। एवमेव अत्र प्रमाणता प्रामाण्यम् एवं प्रमेयतापि समकाले भवति इति स्वीकरणे कोऽपि दोषः नास्ति इति तथा चिन्त्यते चेत् एवम् अङ्गीकर्तुं शक्नुमः इत्युक्तं। प्रमेयता तु तुला प्रामाण्यात्। तो एकस्य पृथक् करणे कः लाभः इत्युक्ते कोऽपि लाभः नास्ति। प्रमेयतायाः पूर्वसिद्धौ प्रमाणस्य वा पूर्वसिद्धौ लाभः कोऽपि नास्ति। यदि लाभश्चेत् तदा कर्तुं शक्यते। प्रमाणस्य पूर्वसिद्धौ लाभः भवति चेत् तथा तादृशः कोऽपि लाभः प्रयोजनं नास्ति। अतः एकस्मिन्नेव काले तथा भवितुमर्हति इति तत्र निश्चयः जातः। अनन्तरं अत्र अन्यः एकः प्रसङ्गः उत्थापितः पूर्व सिद्धान्तिना एव। अत्र इयम् उपलब्धिर्नाम ज्ञानं नाम सेयम् उपलब्धिः प्रत्यक्षादिविषया किं प्रमाणान्तरतः अथ अन्तरेण प्रमाणम् असाधनता इति कश्च अत्र विशेषः इति पृच्छ्यते। इत्युक्ते प्रमाणतः प्रमाणानां सिद्धेः प्रमाणान्तर अपेक्षा अस्ति वा न वा इति। इदानीं प्रमाणप्रमेयो सम्बन्धः स्थापितः। तयोः समकालसम्बन्धः भवति। यत्र प्रमेयता तस्मिन्नेव काले प्रमाणता इति अस्तु। किन्तु प्रमाणस्य प्रमाणत्वसिद्ध्यर्थम् अन्यत् प्रमाणम् अपेक्षितं वा न वा इति चिन्तनीयम्। इदं प्रमाणम् इत्यत्र किं प्रमाणम्? तेनैव भवति वा अन्येन भवति वा? इदं शास्त्रम् इत्यस्तु। शास्त्रस्य शास्त्रत्वं केन सिद्ध्यति? शास्त्रं तु प्रमाणं भवति, किन्तु शास्त्रस्य शास्त्रत्वं प्रमाणत्वं केन सिद्ध्यति इत्युक्ते किमुत्तरम् इति पृच्छति। प्रमाणं प्रमाणम् इत्युक्ते प्रमाणस्य प्रामाण्यं प्रमाणसिद्धिः अन्येन प्रमाणेन भवति वा अथवा स्वयमेव भवति वा इति वक्तव्यं। शास्त्रस्य प्रामाण्यं तु आस्तिकैरेवं मन्यते। शास्त्रस्य प्रामाण्यं सर्वज्ञाद् ईश्वरात् भवति इति। सार्वज्ञाद् ईश्वरात् भवति। तत्र योगसूत्रादौ एवमस्ति। अतः ईश्वरस्य विषये शास्त्रं प्रमाणं, तथैव शास्त्रविषये ईश्वरः प्रमाणं। शास्त्रयोनित्वादिति एकं सूत्रमस्ति ब्रह्मसूत्रे तृतीयसूत्रत्वेन। तत्रापि प्रथमदृष्ट्या अस्मात् शास्त्रस्य उत्पत्तेः वेदादीनाम् उत्पत्तेः शास्त्रप्रामाण्यम् अस्मात् सिद्ध्यति, ईश्वरात् सिद्ध्यति इति। एवमेव ईश्वरसिद्धिः अनेन शास्त्रेण भवति इत्यपि शास्त्रस्य योनिर्भवति इति तथा तत्र
व्याख्यानद्वयं वर्तते, वर्णकद्वयम् एवमेव भवितुमर्हति इति तदैव सिद्धान्तः। किन्तु अत्र एवं पृच्छ्यते अनन्तरसूत्रे, प्रमाणतः सिद्धे प्रमाणानां प्रमाणान्तरसिद्धिप्रसङ्गः। अत्र उच्यते प्रमाणतः प्रमाणानां सिद्धेः। प्रमाणानां सिद्धिः केन भवति? प्रमाणतः भवति। एकस्य प्रमाणस्य सिद्ध्यर्थम् अपरं प्रमाणम् आवश्यकम्। एवं चेत् इदानीं स्वीकृत द्वितीयप्रमाणस्य प्रथमप्रमाणस्य सिद्ध्यर्थं द्वितीयप्रमाणम् आवश्यकं, द्वितीयप्रमाणसिद्ध्यर्थं तृतीयम् आवश्यकम्, एवं चतुर्थम् आवश्यकं, पञ्चमम् आवश्यकम् इति कृत्वा प्रमाणान्तरसिद्धिप्रसङ्गः अनवस्थां प्राप्नोति। प्रमाणान्तरम् आवश्यकम् इति प्रसङ्गेन अनवस्थां प्राप्नोति इत्युच्यते। अत्र भाष्यमेवमस्ति, यदि प्रत्यक्षादिप्रमाणेन उपलभ्यन्ते प्रमाणानि तेन प्रमाणेन उपलभ्यन्ते तद् प्रमाणान्तरमस्ति इति प्रमाणान्तरसद्भावः प्रसज्यते। अतः किं वक्तव्यम्? एकं प्रमाणं सत् तद् प्रमाणमेव भवति, तस्य प्रामाण्यम् अन्येन प्रमाणेन न साधयामः। प्रमाणत्वं स एव चक्षुषः। इदानीं चक्षुषा रूपं पश्यति, तत्र यदि कोऽपि पृच्छति चक्षुषा रूपदर्शने किं मानं, चक्षुषा रूपं दृष्टम् इत्यत्र किं मानम् इत्युक्ते न श्रोत्रेण श्रूयते इत्यतः इति वक्तुं शक्यते वा? श्रोत्रेण श्रूयते इत्यतः चक्षुषा रूपं दृष्टं, चक्षुषा अहम् अपश्यम्। कुतः? श्रोत्रेण मया श्रूयते। अन्येन प्रमाणेन अन्य प्रमाणस्य सम्बन्धः एव नास्ति। श्रोत्रं तु कथमपि रूपविषये प्रमाणं न भवति। रूपविषये तु चक्षुरेव प्रमाणं, तस्य अन्य सहायतापि नास्ति। कदाचित् यत्र चक्षु रूपविषये चक्षुप्रमाणं भवति, स्पर्शेन्द्रियमपि तत्र प्रमाणं भवति, किन्तु तथा आवश्यकता नास्ति। यदि तस्मिन् विषये दृष्टविषये कश्चन संशयः जायते चेत् स्पर्शेनापि तद् निर्णेतुं शक्यते, किन्तु तस्य प्रमाणता अन्येन भवति इति कथमपि वक्तुं न शक्यते। अतः श्रोत्रेण यः शब्दः श्रुतः तद् चक्षुषा अपि प्रमाणीकरणीयम् इति न इत्यर्थः। अतः किं वक्तव्यम्? एकैकस्य प्रमाणस्य स्वीयविषयः पृथक् पृथक् वर्तते। अतः अन्येन प्रमाणेन ज्ञातः विषयः अन्येनापि प्रमाणीकरणीयमिति नास्ति। यदि एवं भवति चेत् तत्र अनवस्थादोषप्राप्तिः, कुत्रापि स्थातुं न शक्यते। कुत्रापि स्थातुं न शक्यते इत्यत्र को दोषः? निश्चयो न भवति इत्ययं दोषः। निश्चयो कथमपि निश्चयः न भवति इति, तथा न करणीयम्। अतः तद् मास्तु इति। प्रमाणतः सिद्धेः प्रमाणानां प्रमाणान्तरसिद्धि प्रसङ्गः इति, तथा मास्तु इति निर्णयः कृतः। अनन्तरं तद्विनिवृत्तेः वा प्रमाणसिद्धिवत् प्रमेयसिद्धिः तद्विनिवृत्तेः इत्युक्ते प्रमाणान्तरविनिवृत्तेः वा प्रमाणसिद्धिवत् प्रमेयसिद्धिः। प्रमाणान्तरविनिवृत्तिरस्ति इत्युक्ते प्रमाणान्तरस्य आवश्यकता अत्र
नास्ति इति निश्चिते प्रमेयसिद्धिर्भवति एव तेनैव प्रमाणेन तद् प्रमेयसिद्धिः यदि प्रत्यक्षादि उपलब्धौ प्रमाणान्तरं निवर्तते तथा चेत् उपलब्धौ अपि प्रमाणान्तरं निर्वर्त्यति अविशेषात् एवं च सर्वप्रमाणविलोपः भवति प्रत्यक्षप्रमाणे कार्ये प्रत्यक्षप्रमाणे साधनीये विषये प्रत्यक्षप्रमाणं न प्रवर्तते प्रमाणान्तरम् अन्वेषणीयम् अनुमानादि अन्यप्रमाणम् अन्वेषणीयम् इत्युक्ते को वा दोषः सर्वत्रैव तत्तद् प्रमाणप्रवृत्ति विषये तत्तद् प्रमाणप्रवृत्ति उपलब्धौ सर्वत्रैव अविश्वासः भवति कुत्रापि विश्वासः नास्ति इदानीं पुस्तकत्वेन ज्ञातः विषयः पुस्तकमेव भवेदिति नियमः न भवेत् अग्रे तस्य निवृत्तिरपि स्यात् एवं भवति चेत् सर्वत्र अनाश्वासप्रसङ्गः अविश्वासप्रसङ्गः तथा मा भूदिति प्रमाणेन सिद्धं वस्तु तथैव भवति अतः प्रत्यक्षप्रमाणस्य निराकरणं कर्तुं न शक्नुमः इति निश्चयः विनिवृत्तिरुच्यते निवृत्तिरित्यर्थः विशेषनिवृत्तिः इत्यर्थः तथा यदि प्रमाणं नास्ति भवति इति एकवारं तथा कल्पयितुं शक्यते प्रमाणं नास्ति किन्तु प्रमेयसिद्धिरस्ति प्रमाणं विनैव प्रमेयसिद्धिः इति अत्र महान् दोषः प्रमाणं विनैव प्रमेयसिद्धिर्भवति चेत् स प्रमेयः इति इत्यपि निश्चयः नास्ति सर्वत्र सर्ववस्तूनां युगपत् सिद्धिर्भवेत् प्रमाणं विना प्रमेयसिद्धौ अङ्गीकृते प्रमाणं विनैव लक्षणम् इत्यादि चक्षुरादि प्रमाणं विनैव प्रमेयस्य सिद्धिर्भवति वस्तूनां सिद्धिर्भवति ज्ञानं भवति इत्युक्ते सर्वज्ञतापत्ति तदा भवति ईश्वरवत् सर्वज्ञतापत्तिरस्ति कुतः ईश्वरस्य तथैव ईश्वरस्य ज्ञानं प्रमाणं विनैव भवति प्रमाणं विना प्रमेयसिद्धिरस्ति ईश्वरस्य अतएव ईश्वरः सर्वज्ञकल्पः सर्वज्ञः वयं तु तथा न स्मः कुतः अस्माकं तु प्रमाणेनैव प्रमेयसिद्धिः इति अत्र न्यायशास्त्रज्ञानं यदि इच्छामः चेत् न्यायशास्त्रस्य अतीव कष्टेन अध्ययनं कर्तव्यम् अन्यथा ज्ञानं न भवति ईश्वरस्य तथा नास्ति कुतः प्रमाणं विनैव ईश्वरस्य प्रमेयज्ञानसिद्धिः अयमपि दोषः विश्वासः इत्युक्ते ईश्वरस्वरूपनिश्चयेन तथा भवति ईश्वरस्वरूपनिश्चयः यथा भवति ईश्वरः अस्ति इति तस्य स्वरूपनिश्चये एव प्रमाणं विना जातुं शक्यते इति मन इन्द्रियाणि आदीनि न सन्ति तेषां सर्वज्ञता तु अस्ति अतः तत्र तथा अस्माकमपि भवेत् यदि प्रमाणं विना प्रमेयसिद्धिर् किन्तु तथा न दृश्यते कुत्रापि न दृश्यते इत्यतः प्रमाणम् अङ्गीकार्यमेव इत्यत्र पुनः एका युक्तिः अस्ति अनन्तरं अग्रिमसूत्रे न प्रदीप प्रकाश सिद्धिवत् तत्सिद्धेः प्रदीप प्रकाश सिद्धिवत् तद सिद्धेः अत्र सिद्धांत लक्षणम् इति लिखितं सिद्धांत लक्षणं न सिद्धांत सूत्रमिदं यदावत् पर्यन्तं सिद्धांत सूत्रमेव
अतः पूर्वोक्तस्य अन्तिमनिर्णयः अत्र निर्णयः उच्यते तत्र क्रमशः एकैकं विषयं निराकृत्य पूर्वक्षिणा उक्तं यत्किञ्चित् तत्सर्वम् एकैकं निराकृत्य निर्णयवाक्यमिदमस्ति तत्र प्रत्यक्षादीनाम् अप्रामाण्यं त्रैकाल्य असिद्धेः इति अष्टमसूत्रे पूर्वपक्ष आरब्धः तस्य अन्तिमनिर्णयः न तथा न इत्युक्ते प्रत्यक्षादीनाम् अप्रामाण्यं त्रैकाल्य असिद्धिरिति न इति निर्णयः कुतः प्रदीपप्रकाशसिद्धिवत् प्रदीपप्रकाशः यथा स्वसिद्धः इत्युक्ते प्रदीपप्रकाशेनैव प्रदीपप्रकाशज्ञानं भवति प्रदीपप्रकाशस्य ज्ञानं केन भवति प्रदीपप्रकाशेन एव यदा विद्युत् ज्ञानं प्रकाशेनैव भवति तद्वत् प्रमाणसिद्धिः प्रमाणेनैव भवति प्रकाशसिद्धिवत् तत्सिद्धेः इत्युक्ते प्रत्यक्षादि प्रमाणानां सिद्धेः एतावत्पर्यन्तं सिद्धान्तस्य निर्णयः यथा प्रदीपप्रकाशः प्रत्यक्षांगत्वाद् दृश्यदर्शने प्रमाणं स च प्रत्यक्षान्तरेण चक्षुषः सन्निकर्षेण गृह्यते एवं प्रदीपभावाभावयोः दर्शनस्य तथा भावात् दर्शनहेतुरनुमीयते प्रदीपस्य प्रयोजनं किं तमसि विषयाणां ज्ञानाय चक्षुषः सहायकत्वेन प्रदीपः प्रवर्तते एवमेव प्रत्यक्षादि प्रमाणमपि अस्माकं प्रमेयज्ञानसहायकत्वेन प्रवर्तन्ते प्रमाणानि प्रवर्तन्ते तदैव कदाचित् चक्षुषा विषयं ज्ञातुं शक्नुमः एवमेव आप्तवचनादपि तथा ज्ञातुं शक्नुमः अत्र पुस्तकमस्ति इति चक्षुषा जानीमः अन्येन उक्तम् अत्र पुस्तकमस्ति इत्यपि आप्तेन उक्तं चेदपि ज्ञातुं शक्नुमः कुत्रचित् विषये तथा भवति सर्वत्र न एवं प्रत्यक्षादीनां यथा दर्शनं प्रत्यक्षादिभिरेव उपलब्धिः इति अङ्गीकार्यमिति समाप्तिः एवमस्ति निश्चयः अतः प्रदीपप्रकाशसिद्धिवत् तत्सिद्धेः प्रत्यक्षादि प्रमाणानां सिद्धेः इति एतावत्पर्यन्तं वस्तुतः प्रत्यक्षविचारः प्रवर्तते अनन्तरम् अनुमानविचारः अग्रे आगमिष्यति मध्ये अन्यापि चर्चा अस्ति इतः परम् एकसूत्रम् अत्र योजितं 20तमसूत्रं तत्तु भाष्यादौ न दृश्यते अतएव पूर्वं मया उक्तम् अस्मिन् एकं सूत्रम् अधिकमस्ति इति 28 सूत्राणि अन्यत्र सन्ति अत्र 29 इति अस्ति एतत् सूत्रं कुत्र भाष्ये अपि व्याख्यानमपि न दृश्यते क्वचित् निवृत्तिदर्शनात् अनिवृत्तिदर्शनाच्च क्वचित् अनेकान्तः इति तत्र सूत्रमिदम् अन्यत्र अस्ति वा न वा इति द्रष्टव्यमेकवारं क्वचित् निवृत्तिदर्शनात् अनिवृत्तिदर्शनात् च क्वचित् अनेकान्तः अत्र सूत्रस्य तात्पर्यं किमिति अपि न ज्ञायते शब्दार्थस्तु एवं भवति क्वचित् निवृत्तिदर्शनात् क्वचित् निवृत्तिदर्शनात् कस्य निवृत्तिदर्शनात् इति प्रमाणनिवृत्तिदर्शनात् इति वा चिन्तनीयम् अनिवृत्तिदर्शनात् क्वचित् प्रमाणप्रयोगदर्शनात् अनिवृत्तिदर्शनात् तथा क्वचित् प्रवृत्तिः क्वचित् अप्रवृत्तिः इति दृश्यते इत्यतः क्वचित् अनेकान्तः अनेकान्तः इति अनिश्चयः एवं भवति इति आक्षेपो वा किमिति न ज्ञायते यतः भाष्यं न लभ्यते इत्यतः तत्र अर्थः कः इति ज्ञातुं न शक्यते कुतः अस्ति ये कस्मिन् पुस्तके अस्ति तत् आनयतु
मम पुस्तके तु नास्ति। तत्र पाठभेदः कदाचित् भवेत्। गुम्बः एवं चेत् द्रष्टुं शक्यते। अस्माकं पुस्तके तु नास्ति, तथा नास्ति। प्रकाशनमेव एतदपि, किन्तु तत् पुरातनम् अस्ति प्रकाशनं। तदा पश्यामः। यथा च अयं प्रसंगो निवृत्तिदर्शनात् प्रमाणसाधनाय उपादीयते एवं प्रमेयसाधनायापि उपादेयो अविशेषहेतुत्वात्। ओहो, एतावदेव। क्वचित् निवृत्तिदर्शनात् अनिवृत्तिदर्शनात् च क्वचित् अनेकान्तः इति। तत्र यथा च अयं प्रसंगः, इदानीं चर्चितः प्रसंगः, प्रत्यक्षम् अधिकृत्य चर्चितः अयं प्रसंगः, प्रसंगो निवृत्तिदर्शनात् प्रमाणसाधनाय उपादीयते। तत्र निवृत्तिर्दृश्यते इति प्रमाणस्य निराकरणं दृष्ट्वा तथैव प्रमाणसाधनाय प्रवर्तते। प्रमाणस्य निराकरणं यत्र क्रियते तत्र प्रमाणसिद्ध्यर्थम् अयं प्रसंगः प्रवर्तते। यः कश्चित् प्रमाणं निराकरोति चेत् तं प्रति अयं प्रसंगः इति उपादीयते। एवमेव प्रमेयसाधनायापि उपादेयः। इत्युक्ते यदि प्रमेयस्यापि निराकरणं केन क्रियते चेत् प्रमेयसाधनायापि अयमेव प्रसंगः प्रयोक्तव्यः। कुतः इत्युक्ते यदि प्रमाणमस्ति चेत् प्रमेयेन भवितव्यम् इत्यादिकं तदेव प्रयोक्तव्यमिति। एवं यथा अविशेषहेतुत्वात्। कुतः? प्रमाणसिद्ध्यर्थं ये हेतवः प्रयुक्ताः ते वा प्रमेयसिद्ध्यर्थमपि प्रयोक्तव्याः। अत्र विशेषः कोऽपि नास्ति। प्रमाणसिद्ध्या एव प्रमेयसिद्धिः। एवं प्रमाण हेतुभिरेव प्रमेयसिद्धिरपि भवति इत्यर्थः। यथा च स्थाल्यादिरूपग्रहणे प्रदीपप्रकाशः प्रमेयसाधनाय उपादीयते एवं प्रमाणसाधनायापि उपादेयो विशेषहेतु अभावात्। सोऽयं विशेषहेतुपरिग्रहमन्तरेण दृष्टान्तः एकस्मिन् पक्षे उपादेयो न प्रतिपक्षः इति अनेकान्तः। एकस्मिन् पक्षे दृष्टान्तः उपादेयो न प्रतिपक्षे दृष्टान्तः इति अनेकान्तो विशेषहेतु अभावात्। विशेषहेतुपरिग्रहे सति उपसंहार अभ्यनुज्ञानात् अप्रतिषेधः इति। तत्र अन्ते अस्ति क्वचित् अनेकान्तः इति। अनेकान्तः इत्युक्ते एकत्र प्रयुक्तः दृष्टान्तः स एव दृष्टान्तः सर्वत्र प्रयोक्तव्यः इति नास्ति। कदाचित् दृष्टान्तस्य परिवर्तनम् आवश्यकं भवेत्, तावदेव अस्ति। किन्तु प्रमाणानां प्रयोगः प्रमाणसाधनेन प्रमेयसिद्धिस्तु अविशेषात् समानं भवति। दृष्टान्तपरिग्रहः पृथक्तया भवति। विशेषहेतु यदि भवति चेत् दृष्टान्तोपि विशेषरूपेण गृह्यते इति। क्वचित् अनेकान्तः इत्युक्ते येषां दृष्टान्तानाम् एव प्रयोगः सर्वत्र भवति इति नास्ति। प्रमाणविषये ये दृष्टान्ताः उक्ताः तेषां प्रमेयविषये कदाचित् परिवर्तनमपि दृश्यते इत्यादिकं वक्तव्यम्। अस्तु, धन्यवादः। कथमत्र स्खलितः इति न जानामि। पृष्ठसङ्ख्या तु सम्यक् अस्ति, मध्ये सूत्रप्रयोगः नास्ति।
किन्तु पाठभेदः अस्ति इति अग्रे द्रष्टव्यम्। अस्मिन् कति सूत्राणि सन्ति इति मिलित्वा दृष्टं वा? एकवारं पश्यन्तु। एतावत्पर्यन्तं सिद्धान्तलक्षणं सिद्धान्तव्याख्या सम्पन्ना अस्ति। सामान्यरूपेण प्रत्यक्षप्रमाणसिद्धिरभवत्। इतः परं विशेषपरीक्षा आरभ्यते। अग्रे 21 सूत्रादारभ्य पुनः पूर्वपक्षः अनन्तरं सिद्धान्तः। अस्माभिः तु साक्षात् अङ्गीक्रियते प्रत्यक्षं प्रमाणमस्ति, तेन प्रमाणेन सर्व प्रत्यक्षविषयाणां सिद्धिर्भवति इति। किन्तु परीक्षकाणां तथा नास्ति। प्रत्यक्षप्रमाणमस्ति चेत् कथमस्ति, कथं प्रवर्तते इति चिन्तनीयम्। अतः एतावत्पर्यन्तं सर्वमस्ति विचारः। प्रत्यक्षलक्षणानुपपत्तिः असमग्रवचनात् इदानीं प्रकारान्तरेण पूर्वपक्षः। पूर्वं तु प्रत्यक्षादीनाम् अप्रामाण्यं त्रैकाल्य असिद्धेः इत्युक्तम्। प्रत्यक्षलक्षण अनुपपत्तिः, प्रत्यक्षलक्षणस्य उपपत्तिरेव नास्ति। सम्यक् लक्षणं न कृतं भवद्भिः। कुतः? असमग्रवचनात्। प्रत्यक्षलक्षणे यद् यद् आवश्यकं तत्सर्वं न योजितम्। अत्रापि किञ्चित् स्खलितं वर्तते। अतः प्रत्यक्षलक्षणं पूर्णं न इत्यर्थः। असमग्रवचनादिति पूर्वपक्षः। समग्रवचनं समग्रप्रत्यक्षलक्षणं नास्ति। कुत इत्युक्ते इतः सिद्धान्तानुसारेण विचारः कर्तव्यः। पूर्वं किम् उक्तम्? आत्ममनस्संयोगेन ज्ञानं जायते। ज्ञानस्य उत्पत्तिः आत्ममनसंयोगेन भवति। प्रथमम् आत्ममनसंयोगः, पश्चात् मनसः इन्द्रियाणां संयोगः, ततः परम् इन्द्रियाणां विषय सन्निकर्षः। एवं भवति क्रमः। अत्र तु केवलम् इन्द्रियाणां इन्द्रियविषय सन्निकर्ष उत्पन्नं ज्ञानम् इत्येव उक्तम्। मनसन्निकर्षविषये उक्तिर्नास्ति, वचनं नास्ति। आत्ममनसन्निकर्षविषयेपि वचनं नास्ति। अतः लक्षणमिदं सम्यक् नास्ति, पूर्णतया नास्ति इति, अपूर्णमस्ति इति आक्षेपः। अतः अत्र एतेषां नैयायिकानां मते आत्ममनसंयोगस्य किं प्रयोजनम् इति अत्र स्पष्टीभविष्यति। प्रत्यक्षलक्षणानुपपत्तिः असमग्रवचनादिति पूर्वपक्षम्। तत्रापि नास्ति। प्रत्यक्षलक्षणं तु एतावत्पर्यन्तमेव अस्ति। अनन्तरं तत्र संयोज्य वदामः। ये आचार्याः सन्ति ते जानन्ति एवमेव अस्ति क्रमः इति। किन्तु तत्रापि इन्द्रियार्थसन्निकर्षजन्यं ज्ञानं प्रत्यक्षमित्येव उक्तम्। तत्र सामान्यलक्षणं तु तथैव भवति एतदनुसारेणापि। इदानीं पूर्वपक्षस्य अभिप्रायः कः? इन्द्रियार्थसन्निकर्षज्ञानात् पूर्वमपि सन्निकर्षद्वौ स्तः इति। आत्ममनसन्निकर्षः, मन इन्द्रियसन्निकर्षः, तौ अत्र न उक्तौ इत्यतः समग्रतया नय असमग्ररूपं लक्षणमिदं। किन्तु अग्रे तु तद् भवति, अर्थादेव तस्य ज्ञानं भवति इत्यादिकं सिद्धान्तं भवति। ततः पूर्वं पूर्वपक्ष अत्र विचारः। न आत्ममनसोः सन्निकर्षाभावे प्रत्यक्षोत्पत्तिः आत्ममनसोः सन्निकर्ष अभावे न उत्पद्यते प्रत्यक्षम्। तत्र हेतुरुच्यते।
आत्ममनसः सन्निकर्षः न चेत् भवत् सिद्धान्त अनुसारेणैव ज्ञानोत्पत्तिर्न। अतः पूर्वम् आत्ममनसंयोगः आवश्यकः। इंद्रियार्थ सन्निकर्ष इंद्रिका अर्थ सन्निकर्षात् पूर्वम् आत्ममनसन्निकर्षः आवश्यकः। ततः एव प्रत्यक्ष उत्पत्तिः, न आत्ममनसो सन्निकर्ष अभावे। आत्ममनस सन्निकर्ष अभावे प्रत्यक्ष उत्पत्तिः न इत्यर्थः। इत्यतः भवतः उक्तलक्षणम् अपूर्णं भवति। तत्र को दोषः? तत्र आचार्यस्य अपूर्णता ज्ञानं दोषः। दोषः इत्यत्र सिद्धान्तकथने, सिद्धान्तवाक्ये तत्सर्वं स्पष्टं भवेत्। यस्य विवक्षा अस्ति प्रक्रियादृष्ट्या यदि स्पष्टं न भवति चेत् आचार्यः अल्पज्ञः पूर्णज्ञानवान् न इति अश्रद्धा भवति। अयं दोषः। अत्र वचनम् आवश्यकम्, आत्ममनसंयोगः अस्ति इति वचनम् आवश्यकं, तद् न उक्तं लक्षणे। इत्यतः तद् विना, आत्ममनसंयोगं विना प्रत्यक्ष ज्ञानं भवति इति नैयायिकैर्न उच्यते। तैरुच्यते प्रत्यक्ष ज्ञानस्य सर्वस्य सामान्येन आत्ममनसंयोग कारणम् इति। अतः तद् वक्तव्यमेव इत्यर्थः। न आत्ममनसोः सन्निकर्षाभावे प्रत्यक्षोत्पत्ति। एवमेव न एतावत् इतः परम् इन्द्रियमनसंयोगोऽपि वक्तव्यः। सदि च इन्द्रियार्थ सन्निकर्षे ज्ञानोत्पत्तिदर्शनात् तथैव तदपि वक्तव्यं। न एतावत् दिग्देशकालाकाशेषु अपि एवं प्रसङ्गः। इदानीम् आत्ममनसंयोगः आवश्यकः, मन इंद्रिय संयोगः, अनन्तरम् इंद्रिय अर्थ संयोगः, ततः प्रत्यक्ष ज्ञान उत्पत्तिः इत्यस्ति। किन्तु यत्र कुत्रापि प्रत्यक्ष ज्ञानम् उत्पद्यते तत्र दिशः सन्ति वा न वा? कस्यामपि दिशि एव ज्ञानम् उत्पद्यते। कालः अस्ति, दिक् देशः अस्ति, आकाशः अस्ति। एते विभुद्रव्याणि सन्ति, विभूनि सन्ति द्रव्याणि, एते सन्ति तत्र। अतः एतेषामपि नामग्रहणम् आवश्यकम्। एतेपि सहायकाः सन्ति। कस्यामपि दिशि ज्ञानोत्पत्ति, प्रत्यक्ष ज्ञानोत्पत्तिः, देशे ज्ञानोत्पत्तिः, काले ज्ञानोत्पत्तिः, आकाशे ज्ञानोत्पत्तिः इति एतानि साधारण कारणानि सन्ति। एतेषां नाम साधारण कारणमिति। असाधारण कारणं भवति तत्तत् चक्षुरादीनि। साधारण कारणं भवति दिग्देश काल आकाशाति। साधारणं कारणं भवति। तत्र धर्माधर्मौ अपि स्तः। तत्र धर्माधर्मं विना तु प्रत्यक्षज्ञानं न भवति। पुण्यापुण्यमपि भवेत्। रूपज्ञाने अपि पुण्यम्, अस्माकं पुण्यं हेतुर्भवति। पुण्येनैव सुन्दरं रूपं पश्यामः। एवमेव सामान्येन तदपि भवति एव। एतत् सर्वं वक्तव्यमासीत्, किन्तु तद् न उक्तमिति दोषः, लक्षणे दोषः इति। पूर्वपक्षसूत्रमेव। पूर्वपक्षसूत्रं, पूर्वपक्षस्य उपस्थापनं क्रियते। प्रथमं संक्षेपेण उक्त्वा प्रत्यक्षलक्षणानुपत्तिः असमग्रवचनादिति प्रतिज्ञा, संक्षेपवाक्यं पूर्वपक्षस्य। अनन्तरं तस्यैव विस्तारः। असमग्रवचनं कथम्? अत्र न आत्ममनसा सन्निकर्षाभावे प्रत्यक्ष उत्पत्तिः, ततः तदपि आवश्यकम्। दिग्देशकालादिषु आकाशेषु अपि एवं प्रसङ्गः। कः प्रसङ्गः? असमग्रवचनप्रसङ्गः। तदपि न उक्तमिति तत्रापि एवं प्रसङ्गः इति।
तदयौगपद्यालिङ्गत्वाच्च न मनसः नास्ति वा ओ मस्त स्खलितम् ज्ञानलिङ्गत्वादात्मनः न अनवरोधः ज्ञानलिङ्गत्वादात्मनः न अनवरोधः नानवरोधः अत्र समाधानमुच्यते पूर्वसूत्रपर्यन्तं पूर्वपक्षस्य विस्तारः अनन्तरं चतुर्विंशतिसूत्रे प्रत्यक्षलक्षणसिद्धान्तसूत्रमिति तद् सम्यक् अस्ति ज्ञानलिङ्गत्वादात्मनः ज्ञानम् आत्मनः लिङ्गम् इत्युक्ते ज्ञानं तद् गुणम् आत्मनः गुणः न च असंयुक्ते द्रव्ये संयोगजस्य गुणस्य उत्पत्तिर्भवति इत्युक्ते ज्ञानम् उत्पद्यते चेत् अवश्यम् आत्मनः संयोगः तत्र अस्ति इति वक्तव्यम् अतः पृथक् कथने प्रयोजनं नास्ति इत्यर्थः प्रत्यक्षज्ञानम् उत्पन्नम् प्रत्यक्षज्ञानम् उत्पन्नम् इत्यस्य को अर्थः तत्र आत्ममनसंयोगः जातः नैयायिकमतानुसारेण आत्ममनसंयोगः जातः इत्येव अर्थः अतः आत्मनः तद् लिङ्गं भवति लक्षणं भवति अहं प्रत्यक्षं रूपं जानामि इति एतावत् कथने एव आत्ममनसंयोगादिकं सर्वम् उपलक्ष्यते पृथक् कथनस्य आवश्यकता नास्ति यथा अहमत्र उपविष्टोऽस्मि इति यदि वचनं भवति तस्य को अर्थः मम शिरः अपि अत्र अस्ति पादौ अपि स्तः पृष्ठभागमपि अस्ति उपरि भागमपि सर्वमस्ति इत्येव अर्थः अत्र अहमस्मि इत्युक्ते मम शरीरम् अत्र आगतमस्ति एतत् सर्वं पृथक् वक्तव्यं नास्ति एवमेव अहं जानामि इत्युक्ते आत्मज्ञानलिङ्गत्वाद् आत्मनः आत्मनः लक्षणत्वात् किं लक्षणमात्मनः ज्ञानमेव लक्षणम् अतः न अनवरोधः अनवरोधः इत्युक्ते असङ्ग्रहः न अत्र सङ्ग्रहः न कृतः इति एव पूर्वपक्षस्य आक्षेपः आत्ममनसंयोगादीनां सङ्ग्रहः लक्षणे नास्ति इति किन्तु तद् न दोषाय अनवरोधः न इत्युक्ते अनवरोधः असङ्ग्रहः दोषाय नास्ति तद् वक्तुं शक्यते यदि अधिककथने अधिकं ज्ञानं न भवति तदा चेत् अधिकं न वक्तव्यं पदमेकमपि अधिकं न वक्तव्यम् इति तस्य प्रयोजनं नास्ति चेत् प्रयोजनम् अस्ति चेत् दृश्यते चेत् वक्तव्यमपि किन्तु अत्र पृथक् प्रयोजनं नास्ति आत्ममनसंयोगः मन इन्द्रियसंयोगः अनन्तरम् इन्द्रियविषयसंयोगः इति कथने पृथक् प्रयोजनं नास्ति इति कृत्वा केवलम् इन्द्रियार्थसंयोगः इत्येव मुख्यं लक्षणं प्रत्यक्षस्य कृतम् तदा अधिककथने कष्टं भवति पुनः सूत्रं तु दीर्घी भवति दीर्घं सूत्रं भवति तद् स्मरणार्थं क्लेशः अतः अल्पाक्षरम् असन्दिग्धम् इति लक्षणमस्ति अल्पाक्षरेण भवितव्यं सूत्रस्य अतः एवमस्ति एतावदेव तद् लक्षणेन ज्ञानलिङ्गत्वाद् आत्मनः न अवरोधः न तत्र दोषः न एवमेव तद अयौगपद्यलिङ्गत्वाच्च न मनसः पूर्वस्मात् न अवरोधः अवरोधः इति शब्दः अनवरोधः इति शब्दः अनुवर्तते अत्रापि युगपज्ञान अनुपपत्तिर्मनसो लिङ्गम् इति मनसः लक्षणं पूर्वमुक्तम्
षोडश प्रथम आह्निके षोडशसूत्रे तदत्रापि अस्ति इति तत्र कथने उच्यमाने सिद्ध्यत्येव मनसः सन्निकर्ष अपेक्षः इन्द्रियार्थ सन्निकर्षः इति तत्रैव उक्तं ज्ञान मनसः लक्षणे तद् अयौगपद्यं तदिति प्रत्यक्ष ज्ञान अयौगपद्यं युगपद् अभावः युगपद् न भवति यत्र युगपद् ज्ञानं न भवति तत्र किं वक्तव्यं मनसः संयोगः अस्ति इति वक्तव्यं तदेव पूर्वं लक्षणे उक्तम् अतः द्वितीयमपि मन इन्द्रिय संयोग विषये अपि अधिकं आवश्यकता कथनस्य आवश्यकता नास्ति तद् पूर्वोक्तमेव ज्ञातव्यमिति तद् अयौगपद्यात् प्रत्यक्ष अयौगपद्यात् सर्वेषां प्रत्यक्ष विषयाणां ज्ञानं युगपद् न भवति इति दृष्ट्वा किं ज्ञातव्यम् एकैकस्यैव विषयस्य मनः संयोगः जातः इति ज्ञातव्यं भवति अतः तद्लिङ्गाच्च न मनसः पृथक् ग्रहणं तदपि दोषाय न भवति ज्ञानाद् आत्मसंयोगस्य निश्चयः एवमपि अयोगपद्य ज्ञानात् मनसः अपि संयोगस्य निश्चयः इति कृत्वा पृथक् तयोः कथनं न इष्यते न आवश्यकं भवति इति अनन्तरं च प्रत्यक्षनिमित्तत्वाच्च इन्द्रियार्थयोः सन्निकर्षस्य स्वशब्देन वचनम् अनन्तरं प्रश्नः भवेत् यदि ज्ञानेन आत्ममनसंयोगः ज्ञायते अयौगपद्यज्ञानेन मनसः संयोगः ज्ञायते चेत् यथा प्रत्यक्षज्ञानं भवति तदा इन्द्रियार्थसंयोगोऽपि ज्ञायते एव तदा वक्तुं शक्यते यदा तेनैव न्यायेन अत्रापि इन्द्रियार्थसंयोगः अस्ति एव इन्द्रियार्थसंयोगं विना ज्ञानानुपपत्तिः इति अनुपपत्त्या तदेव भवितुमर्हति कुतः इन्द्रियार्थसन्निकर्ष उत्पन्नं ज्ञानं प्रत्यक्ष इति कथने किं प्रयोजनं ततः पूर्वदेव प्रयोजनं नास्ति इति चेत् न अस्य प्रयोजनमस्ति कुतः इत्युक्ते अन्येषां प्रमाणानाम् अनुमानादीनामपि आत्ममनस्संयोगः इत्यादिकं समानमस्ति आत्ममनस्संयोगः अनुमानेऽपि अस्ति यत्र यत्र ज्ञानं तत्र तत्र सर्वत्र अस्ति अतः आत्ममनस्संयोगादीनाम् अन्येषामपि प्रमाणानाम् अस्ति इति अत्र विशेषः कोऽपि न स्यात् किन्तु अत्र प्रत्यक्षे विशेषः कः विशेषलक्षणं किम् इन्द्रियार्थ संयोगः विशेषः अनुमाने इन्द्रियार्थ संयोगः नास्ति उपमाने सादृश्यज्ञानेन भवति शब्दे तु पदज्ञान पदपदार्थज्ञानेन भवति अतः इन्द्रियार्थ संयोग विशेषज्ञानं तु अत्रैव प्रत्यक्षे एव अस्ति इत्यतः अत्र इन्द्रियार्थ सन्निकर्षवचनं स्वशब्देन आवश्यकं भवति तावदेव लक्षणम् इति प्रत्यक्ष निमित्तत्वाच्च इन्द्रियार्थयोः सन्निकर्षस्य इन्द्रियार्थ सन्निकर्षस्य प्रत्यक्ष निमित्तत्वात् तस्य स्वशब्देन वचनं स्वशब्देन इति सूत्रशब्देन सूत्रे यानि वचनानि सन्ति शब्दाः सन्ति तैरेव अत्र तस्य लक्षणं कृतमिति ज्ञातव्यं प्रत्यक्ष निमित्तत्वात् प्रत्यक्ष निमित्तं तु अत्र विशेषः इन्द्रियार्थयोः सन्निकर्षः इति अन्यथा केवलं प्रत्यक्ष ज्ञानम् इत्युक्ते अन्यत्र अधिव्याप्तिर्भवति अनुमानादौ अपि अधिव्याप्तिर्भवति इदानीं तु अनुमानाद् पृथक् प्रत्यक्ष ज्ञानं कुतः अनुमाने इन्द्रियार्थ संयोगः नास्ति पर्वतो वह्निमान् इत्यत्र वह्नेः
संयोगः प्रत्यक्षेण नास्ति, इन्द्रियार्थ संयोगः नास्ति, अतः अनुमानाद् पृथक् भवति प्रत्यक्षमिति ज्ञातुं शक्यते। अतः प्रत्यक्षस्यैव इन्द्रियार्थ सन्निकर्षस्य विशेष उपायत्वात् विशेषग्रहणम् अत्र लक्षणं भवति। यत्र लक्षणं भवति सामान्यतः विशेषग्रहणमेव लक्षणं भवति। असाधारण धर्मो लक्षणम् इत्यपि अस्ति। असाधारण धर्मः यदि भवति चेत् विशेषण लक्षणं तदेव भवति। अन्यत्र सधर्मः न दृश्यते, एकस्मिन्नेव दृश्यते चेत् असाधारण धर्मः सः, तदेव लक्षणं कर्तुं युक्तम्। एवमेव अत्रापि इन्द्रियार्थ सन्निकर्षः असाधारणं लक्षणं प्रत्यक्षस्य, तदेव अत्र लक्षणं कृतमित्यर्थः। सुप्त व्यासक्त मनसां च इन्द्रियार्थयोः सन्निकर्ष निमित्तत्वाद् अत्र एतस्मिन् विषये आत्ममन संयोग विषये मन इंद्रिय संयोग विषये अनुकूलस्तर्कः कः इत्युक्ते एतत् सर्वं मिलित्वा प्रत्यक्षज्ञानं भवति इत्यत्र अनुकूलस्तर्कः एवमस्ति। सुप्त व्यासक्त मनसाम्, एकः सुप्तः, सुप्तः इति सुषुप्तिं गतः, गाढनिद्रां गतः, तत्र ज्ञानं न भवति। कुतः? तत्र आत्ममनसंयोगः नास्ति। सुषुप्ति अवस्थायाम् आत्ममनसंयोगः विच्छिन्नः, अतः तत्र ज्ञानं न भवति। एवं व्यासक्तमनसः, व्यासक्तमनाः भवति अन्यत्र मनाः। श्रवणकाले तस्य मनः अन्यत्र गतं, श्रवणकाले अन्यत् किमपि चिन्तयति, तदा स श्रोतुं न पारयति, श्रवणं तस्य न भवति। अन्यत्र मनाः भूवं न श्रौषम्, अन्यत्र मनाः भूवं न अदर्शम् इति वदति सः। अतः व्यासक्तमनसः अन्यासक्तमनसः श्रवणादिकं प्रत्यक्षज्ञानं न भवति। तेन किं ज्ञायते? इन्द्रियेण मनसः संयोगः न जातः इति। सुषुप्ति अवस्थायाम् आत्ममन संयोग अभावज्ञानम्, अन्यत्र व्यासक्तमनसः मनसः इंद्रिय असंयोगज्ञानम्। श्रोत्रेन्द्रियं तु प्रवर्तते, किन्तु मनः तत्र नास्ति इति ग्रहणं नास्ति। एवमस्ति, अनुभवः अस्माकं सर्वेषाम् अनुभवः तदेव अस्ति। अतः व्यासक्तमना च इन्द्रियार्थयोः सन्निकर्ष निमित्तत्वात् तत्काले मन आत्मसंयोगो वा मन इंद्रिय संयोगो वा नास्ति इति वक्तव्यम्। इंद्रिय विषय सन्निकर्षः जातः, इदानीं विषयः अस्ति अग्रे, इंद्रिय सन्निकर्षोऽपि अस्ति, निश्चितदूरे वर्तते इति, किन्तु विषयज्ञानं न भवति। दृष्ट्वापि पश्यन्नपि न पश्यति। किं तत्र कारणम्? आत्ममनसंयोगः, सः सुप्तः भवति। इदानीं मध्ये मध्ये सुप्तः भवति, निद्राति, तदा चेत् ग्रहणं न भवति, निद्रा आयाति, तदापि ग्रहणं न भवति। कुतः? आत्ममनसंयोगः नास्ति इति। एवमपि मध्ये अन्यत्र मनाः भवति चेत् तदापि इन्द्रियार्थसंयोगे अपि ज्ञानं न भवति, कदाचित् तदेव भवति। पुस्तकं तु एवं गृहीत्वा किमपि तत्र पठितुम् इच्छति, किन्तु मनः अन्यत्र अस्ति चेत् किं पठितमिति ज्ञातुं न शक्यते। किं श्रवणेन्द्रियेण किं ज्ञानं, चक्षुषा किं भवति इत्यादि विवेचनमपि न भवति, अर्धसुप्तः इव भवति सः।
अन्यत्र मनः भवति चेत् अर्धसुप्तः किमपि ज्ञातुं न शक्यते। अतः तस्मादेवं ज्ञायते इन्द्रिय अर्थ सन्निकर्षेऽपि मन सन्निकर्षः मन इन्द्रिय सन्निकर्षः आत्ममन संयोगश्च आवश्यकः इति। अतः एतद् अनुकूलस्तर्कः इत्युच्यते। पूर्वोक्त विषये अनुकूलस्तर्कः प्रदर्शितः। अनुकूलस्तर्कः कथं भवति? अनुभवेन भवति। यद् सर्वम् अस्माकम् अनुभवे अस्ति इत्यतः दृष्टान्तत्वेन अनुकूलतर्कः उपादीयते। अस्तु, अत्रैव एकम् अपि सूत्रमस्ति, तत् समाप्य तैश्च अपदेशः ज्ञानविशेषाणाम् तदा इन्द्रिय तैः इन्द्रियैश्च अपदेशः व्यपदेशः ज्ञानविशेषाणां व्यपदेशः। यदा घ्राणेन गन्धज्ञानम् इति व्यपदेशः। गन्धज्ञानम् अस्य को अर्थः? घ्राणेन्द्रियस्य गन्धेन सह सन्निकर्षः सञ्जातः, तत्र मनस्संयोगः आत्मसंयोगस्य सञ्जातः इत्यर्थः। ज्ञानं कस्मादागतम्? आत्ममन संयोगादेव आगतमस्ति। अतः गन्धज्ञानम् इत्यत्र गन्धः बहिष्ठः विषयः, तद् ज्ञानार्थं घ्राणेन्द्रियस्य प्रवृत्तिः। तत्र यद् ज्ञानम् आगतं तद् आत्ममन संयोगात् आगतम्। एवं तैश्च व्यपदेशः, तैः इन्द्रियैः व्यपदेशः भवति तत्तद् ज्ञानानां, गन्धज्ञानं शब्दज्ञानं रूपज्ञानम् इत्यादि व्यपदेशः भवति। एवं प्रत्यक्षज्ञानं षोढा भवति इत्यर्थः। प्रत्यक्षज्ञानं षट्प्रकारेण षोढा भवति प्रत्यक्षज्ञानं। मनसा चिन्तनादिविषयज्ञानं तदा भवति। एवं प्रत्यक्षज्ञानविषये किञ्चिदुक्तम्। इतः परं पुनः पूर्वपक्षः किमपि वदति तद्विषये, व्याहदत्वादित्यादि तत्र अग्रे चिन्तयामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। श्रीगुरुभ्यो नमः। हरिः ॐ। नारायण।